ॐ देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अद्य वयं परमहंस परिव्राजकाचार्यवर्याणां मधुसूदन सरस्वतीनां प्रस्थान भेद इति लघु प्रबन्धस्य चिन्तनं कुर्मः। तदर्थं वयं सर्वे उपस्थिताः। अस्मिन् प्रस्थान भेदस्य चिन्तने भवतां सर्वेषां स्वागतम्। सर्वेषां हस्ते पुस्तकम् अस्ति चेत् पठामः। पठनेन यत् न अवगम्यते, यत्र काठिन्यं भवति तत्र चिन्तनं कुर्मः। भवान् प्रत्यक्षः इति कारणेन भवान् एव प्रधानः इति पठामः वा तर्हि? अथ सर्वेषां शास्त्राणां भगवति एव तात्पर्यं साक्षात् परम्परया वा इति समासेन तेषां प्रस्थानभेदः अत्र उद्दिश्यते। आचार्याः वदन्ति सर्वेषां शास्त्राणां परमतात्पर्यं भगवत् दर्शनं, भगवद् विषये ज्ञानं। तत्र कानिचन शास्त्राणि साक्षात् भगवद्दर्शनाय उपयोगीनि भवन्ति, कानिचन शास्त्राणि परम्परया भगवद्दर्शनाय उपयोगीनि भवन्ति, तत्त्वज्ञानाय उपयोगीनि भवन्ति। परम्परया इति अवगतं वा? अस्तु। भगवति येषां शास्त्राणां तात्पर्यं तानि शास्त्राणि आधारीकृत्य अस्माकं प्रस्थानं भवति। तस्मात् ग्रन्थस्य नाम प्रस्थानभेदः। तानि प्रस्थानानि कति विधानि सन्ति? एकमेव प्रस्थानं वा अनेकानि प्रस्थानानि? तर्हि अनेकानि प्रस्थानानि सन्ति इति किञ्च सर्वेषामपि समाहारः एकस्मिन् परमात्मनि एव भवति। सामान्यतया तु अयं विषयः वयं सर्वे जानीमः, वयं वदामश्च। सर्वदेव नमस्कारः केशवं प्रति गच्छति। तेन वाक्येन वयं कथमपि जानीमः। तर्हि तत्र कानि शास्त्राणि? तदग्रे वदन्ति ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति चत्वारः वेदाः। प्रधानतया चत्वारः वेदाः, चत्वारि प्रस्थानानि। ऋग्वेदस्य अभ्यासेन परमात्मबोधो भवति, यजुर्वेदस्य अध्ययनेन परमात्मबोधो भवति,
सामवेदस्य अध्ययनेन परमात्मबोधो भवति, अथर्ववेदस्य च अध्ययनेन परमात्मबोधो भवति इति इमानि चत्वारि प्रस्थानानि प्रधानानि। अग्रे वदन्ति वेदस्य अध्ययनेन परमात्मबोधः भवति सत्यं, किञ्च वेदस्य बोधः कथम्? किं ऋग्वेदस्य पुस्तकं हस्ते गृह्णीमः तेन ऋग्वेदः ज्ञायते वा? यजुर्वेदस्य केवलं पुस्तकदर्शनेन यजुर्वेदबोधो भवति वा? तर्हि न। तर्हि वेदस्य बोधार्थं किम् आवश्यकम्? तत् वदन्ति शिक्षा, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं, कल्पः इति वेदाङ्गानि 6। इमानि वेदाङ्गानि वेदस्य बोधाय उपकारकाणि भवन्ति। एतैः अङ्गैः वेदस्य सम्यक् परिचयः, सम्यक् बोधः भवितुमर्हति। इमम् अंशं महर्षिः पाणिनिः शिक्षायां वदति। तत्र सः वदति अंगानां स्वरूपं परिणामश्च। छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते, ज्योतिषामयनं चक्षुः, निरुक्तं श्रोत्रमुच्यते, शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं, तस्मात् साङ्गमधीत्येव ब्रह्मलोके महीयते। अत्र महर्षिः पाणिनिः वदति छन्दः इति यदङ्गमस्ति तद् वेदस्य पादस्थाने घण्टा। कल्पशास्त्रमिति यदस्ति, कल्पसूत्राणि, तानि वेदस्य हस्तस्थाने भवन्ति। अनन्तरं ज्योतिषशास्त्रं वेदस्य नेत्रस्थाने, ज्योतिषाम् अयनं चक्षुः, निरुक्तशास्त्रं वेदस्य श्रोत्रस्थाने, कर्णस्थाने, नासिकास्थाने शिक्षाशास्त्रं, मुखस्थाने व्याकरणशास्त्रम्। एवं 6 अंगानि वेद बोध परंपरया परमात्म बोधकानि भवन्ति। अत्र श्रोत्रस्थाने किम् उक्तवान्? निरुक्तं श्रोत्रमुच्यते। एवं 10 प्रस्थानानि एतावता सम्पन्नानि। अग्रे इतोपि 4। तत्र एकं पुराणविद्या, द्वितीयं न्यायविद्या, तृतीयं मीमांसाद्वयं, चतुर्थं धर्मशास्त्रम्। एवं 4 प्रस्थानानि परंपरया वेदार्थ उपब्रह्मण द्वारा परमात्म तत्व प्रतिपादकानि अथवा बोधकानि भवन्ति। पुराणेषु महापुराणानि, उपपुराणानि, पुराणानि, स्थलपुराणानि एवं अनेके भेदाः सन्ति खलु। तस्य समाधानाय वदति उपपुराणानामपि पुराणे अन्तर्भावः। शास्त्रेषु अपि अनेकानि शास्त्राणि भवन्ति, यथा कणादस्य वैशेषिकशास्त्रं। भवान् केवलं न्यायशास्त्रमेव उक्तवान्, तर्हि वदति वैशेषिकशास्त्रस्यापि न्यायशास्त्रे एव अन्तर्भावः। तद्वदेव
मीमांसा इति कथनेन वेदान्तशास्त्रमपि संगृहीतं भवति। धर्मशास्त्रं नाम किं जिज्ञासा भवति। तदर्थं वदति मुख्यत्वेन धर्मशास्त्रम् इत्यस्य अर्थः स्मृतिग्रन्थाः। धर्मशास्त्रं तु वै स्मृतिः इति स्मार्तवचनं प्रसिद्धम्। किञ्च यानि अन्यानि शास्त्राणि वा अन्ये ग्रन्थाः वा अन्याः विद्याः वा समुपलभ्यन्ते, किं तेषां सर्वेषामपि अत्र अन्तर्भावः भवति वा? तर्हि धर्मशास्त्रे एव बहूनाम् अन्तर्भावः भवति इति अत्र आचार्यः प्रतिपादयति। तर्हि धर्मशास्त्रे केषां केषाम् अन्तर्भावः? महाभारतस्य, रामायणस्य, यद्यपि महाभारत रामायणौ इतिहासौ, किञ्च तेषां परमतात्पर्यम् इतिहासकथने नास्ति, चरित्रकथने अपि नास्ति, कथाकथने तु नास्त्येव नास्ति। तेषां परमतात्पर्यं धर्मकथने एव अस्ति इति कारणेन महाभारत रामायणौ अपि धर्मशास्त्रान्तर्भूतौ। ततश्च सांख्यशास्त्रं महर्षेः कपिलस्य, योगशास्त्रं महर्षेः पतञ्जलेः, पाशुपतं शैवदर्शनमिति, तथैव वैष्णवानां पाञ्चरात्रं, वैखानसं, भागवतं, सात्वतमिति तेषामपि सर्वेषाम् अन्तर्भावः धर्मशास्त्रे एव भवति इति कृत्वा विद्याः कति सन्ति? 14 विद्याः। एवम् अहं वदामि इत्येव न आचार्यः वदति, अहं यद् वदामि तदेव पुरा महर्षिः याज्ञवल्क्यः अवदत्। महर्षिः याज्ञवल्क्यः स्मृतिग्रन्थे एवं वदति, पुराण न्याय मीमांसा धर्मशास्त्रांग मिश्रिताः वेदास्थानानि विद्यानां धर्मस्य च 14। भारतीयानां विद्याः कति सन्ति? तर्हि 14 विद्याः। अस्माकं लौकिकजीवने अपि अस्य अन्तर्भावः कथञ्चन भवति। यथा महाराष्ट्रप्रान्ते उपनयन संदर्भे यदा बटुः प्रथमवारं मातुः समीपे भिक्षां याचते, तदा माता तम् आशिषं वदन् किं वदति? 4 वेद 6 शास्त्र 18 पुराण पठता भव। तात्पर्यं किम्? 4 वेदानां 6 शास्त्राणां 18 पुराणानां च त्वम् अध्ययनं कुरु, तदर्थं भवान् इदानीम् उपनीतः, नाम गुरोः सकाशे प्रापितः। उपनयनम् इत्यस्य तात्पर्यं गुरोः सकाशे प्रापणम्। इमं विशेषम् आश्रित्य एव आचार्याणां विषये वन्दनं कुर्वन्तः शिष्याः वदन्ति, श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। श्रुति स्मृति पुराणानाम् आलयं। भगवान् शंकराचार्यः सर्वज्ञकल्पः इति सर्वेषां भारतीयानां विश्वासः, श्रद्धा। कुतः? काश्मीर क्षेत्रे सरस्वती पीठे एकं स्थानं विद्यते। तत् स्थानम् आरोढुं केवलं सर्वज्ञः एव प्रभवति, न अन्ये। एवम् अस्माकं कश्चन नियमः आसीत् पूर्वम्।
सर्वेषां कृते तत्र प्रवेशः अस्ति। कोऽपि आगत्य तत्र सरस्वत्याः पुरतः विदुषां सभायां सर्वासु विद्यासु यदि अप्रतिहतं पाण्डित्यं पारंगतत्वं च प्रदर्शयति, पुनश्च सः विद्या विनय संपन्नः भवति, तर्हि तादृशः पुरुषः एव सर्वज्ञपीठम् आरोढुम् अर्हति। बहोः कालात् वर्षाद् वा शतसंवत्सराद् वा न जानीमः, किञ्च बहोः कालात् तत्र कोऽपि न आरूढवान्, यतो हि तादृशः कोऽपि नैव उत्पन्नः। शङ्करः अधिकं वयं न जानीमः, किञ्च शङ्करः प्रायः तस्मिन् समये एकः एव तादृशः यत् केरले सम्भूय सर्वाणि शास्त्राणि पठित्वा पाठयित्वा भाष्यादिकं विरचय्य तत्र सरस्वत्याः दर्शनार्थं गतवान्। तत्र सभायां सर्वेषां समाधानम् अपि अकरोत्। तेन सर्वेपि सन्तुष्टाः प्रसन्नाः तम् अत्यन्तम् आदरेण तस्मिन् आसने उपाविष्टवन्तः। भवानेव योग्यः इति। तस्मात् शिष्याः वदन्ति श्रुतिस्मृतिपुराणानाम् आलयम्। यतो हि एताः विद्याः श्रुतयः नाम चत्वारः वेदाः, स्मृतयः नाम यत् धर्मशास्त्रे ये ग्रन्थाः आगताः ते सर्वेपि स्मृतयः, पुराणं पुराणे अन्तर्भूताः। एवं तत्रापि वयं पश्यामः इमानि स्थानानि अथवा इमे मार्गाः। किमर्थं तर्हि विद्यानां धर्मस्य च स्थानानि। एताः 14 विद्याः विद्यानां तात्पर्यं ज्ञाने भवति। तर्हि ज्ञानप्राप्तये इमाः 14 विद्याः, तथैव धर्मस्य अवबोधाय च इमाः 14 विद्याः इति यत् महर्षिः याज्ञवल्क्यः पूर्वमुक्तवान् तस्यैव संग्रहेण निरूपणं पुनः एकवारं मधुसूदन सरस्वती अस्मिन् प्रबन्धे करोति। एताः एव 14 विद्याः चतुर्भिः उपवेदैः सह मिलिताः 18 संख्याकाः भवन्ति। तेन केचन वदन्ति खलु 18 विद्याः सन्ति इति। भवतु नाम 18 विद्याः इति तत्र आपत्तिः नास्ति, किञ्च तासाम् उपविद्यात्वं विद्यते चतुस्ॄणाम् इति कारणेन साक्षात् तेषां गणनं नास्ति। तथा पश्यामः चेत् अनन्तपारं किल शब्दशास्त्रं सत्यं खलु। अनन्तपारं किल शब्दशास्त्रं स्वल्पं तथायुर्बहवश्च विघ्नाः सारं ततो ग्राह्यमपास्य फल्गु हंसो यथा क्षीरमिवाम्बुमध्यात्। विष्णुशर्मा पंचतंत्रस्य आरंभे वदति। शब्दशास्त्रं तु अनन्तमस्ति, किञ्च 14 विद्याः यतो हि मनुष्यजीवनस्य परमतात्पर्यं भगवती अस्ति, तस्मात् एतासाम् अध्ययनं प्रत्येकेन अपि भारतीयेन कर्तव्यम् इति। तदेव अग्रे
संग्रहेण वदति सर्वेषाञ्च आस्तिकानाम् एतावन्ति एव शास्त्रप्रस्थानानि अन्येषामपि एकदेशिनाम् एतेषु एव अन्तर्भावात्। एकदेशिनां ये संपूर्णस्य समग्रस्य धर्मस्य वा समग्रस्य परमात्मनः वा चिन्तनम् अकृत्वा केवलम् एकम् अंशं स्वीकृत्य वदन्ति तेषां यथा वयं किं वदामः तैत्तिरीये अस्ति खलु तत् सृष्ट्वा तदेवानुप्राविशत् तत् सृष्ट्वा तदेवानुप्राविशत् इमम् अंशं केवलं भारतीय तत्वज्ञाने एव दृश्यते न तु अन्यत्र। तत् सृष्ट्वा एतावत् पर्यन्तं सर्वे अङ्गीकुर्वन्ति किञ्च अनन्तरं किं वदन्ति सः सप्तमे आकाशे तिष्ठति सः अत्र नागच्छति तस्मात् एकदेश। तर्हि सच्चिदानन्दं ब्रह्म इत्यत्र सदित्यस्य ग्रहणमेव नास्ति एव। अस्तु ये आस्तिकाः तेषां सर्वेषामपि एतावन्ति एव शास्त्रप्रस्थानानि मार्गाः सन्ति। पुनः अत्र प्रश्नः पूर्वपक्षः कृतः ननु नास्तिकानामपि प्रस्थानान्तराणि सन्ति खलु। तर्हि तेषां विषये किं तस्य समाधानमपि वक्तुम् अग्रे वदन्ति। यथा नास्तिक प्रस्थानेषु प्रथमं भवति बौद्धानां मध्ये चत्वारः भेदाः भवन्ति माध्यमिकाः योगाचाराः सौत्रान्तिकाः वैभाषिकाः इति। तत्र माध्यमिकाः शून्यवादिनः सर्वं शून्यम् इति तेषां सिद्धान्तः। एतेषां विषये अधिकं यदि जिज्ञास्यं तर्हि सर्वदर्शनसंग्रहे प्रत्येकस्यापि दर्शनस्य स्वतन्त्रतया संग्रहेण चिन्तनम् अस्ति। कः तेषां सिद्धान्तः तेषां किं प्रमाणं तेषां मोक्षः कः पुरुषार्थाः के इति सर्वं तत्र प्रतिपाद्यते। शून्यवाद ते माध्यमिकाः तेषाम् एकं प्रस्थानमस्ति सर्वं क्षणिकम् एवं वदन्तः केचन योगाचाराः तेषामपि एकं प्रस्थानमस्ति सर्वं विज्ञानम् इति सौत्रान्तिकानाम् एकं प्रस्थानमस्ति। तथैव सर्वं दुःखम् इति वैभाषिकाणाम् एकं प्रस्थानमस्ति। किञ्च तथैव अग्रे वदन्ति एवं सौगतानां प्रस्थानचतुष्टयम्। सौगतः इत्यस्य अर्थः बुद्धः। चार्वाकाणाम् एकं प्रस्थानमस्ति देहात्मवादः। तस्मादेव ते वदन्ति खलु भस्मीभूतस्य देहस्य पुनरागमनं कुतः। एवं देहात्मवादम् एकं प्रस्थानं चार्वाकाणां। तथैव जैनानाम् एकं प्रस्थानमस्ति दिगम्बराणां। दिगम्बरः नाम जैनः। अत्र तेषां देह परिमितो आत्मा
एवं तेषां सिद्धान्तः। अश्वस्य आत्मा अश्वाकारः, गजस्य आत्मा गजाकारः, वृषभस्य आत्मा वृषभाकारः, एवं तेषां सिद्धान्तः। पुरुषस्य आत्मा पुरुषाकारः, स्त्रीणाम् आत्मा स्त्री आकारः, एवं तेषां सिद्धान्तः। कश्चन स्थूलः भवति तर्हि तस्य आत्मा अपि स्थूलः, कश्चन कृशः भवति तस्य आत्मा कृशः, कश्चन बालः भवति तस्य आत्मा बालः, वृद्धः भवति, एवं तेषां सिद्धान्तः। अस्तु, तेषाम् एकं प्रस्थानम्। एवं नास्तिकानाम् अपि षट् प्रस्थानानि सन्ति। तानि कस्मात् नोच्यन्ते? तेषां प्रस्थानानां विचारः अत्र किमर्थं नास्ति, कुतो न वदन्ति? सत्यम्, इमानि षट् प्रस्थानानि सन्ति इति सत्यम्, किञ्च तेषां वेदबाह्यत्वात्। इमानि प्रस्थानानि वेदबाह्यानि, वेदं तिरस्कृत्य इमानि प्रस्थानानि प्रवर्तन्ते इति कारणेन तेषां विचारः अनावश्यकः। यतो हि परमात्मा वेदैकबोध्यः, वेदैकगम्यः। सत्यं खलु? यथा भगवद्गीतायां 15 अध्याये भगवान् श्रीकृष्णः स्वयमेव अर्जुनाय वदति, वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहम् अहं वेदवित् एव इति कारणेन समग्रस्य परमात्मनः बोधः वेदं विना असंभवः। यतो हि केवलं परमात्मनः इत्येव न, धर्मस्य विषये अपि तथैव अस्ति। धर्मः अपि अत्यन्तं सूक्ष्मः। धर्मः दृश्यते वा? धर्मः श्रूयते वा? नहि। धर्मः अपि अत्यन्तं सूक्ष्मः। तर्हि कथं भवेत् धर्मस्य बोधः वेदं विना? मीमांसकाः तदेव वदन्ति। प्रत्यक्षेण अनुमित्यावा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता। प्रत्यक्ष साहाय्येन, अनुमान साहाय्येन, उपमान इत्यादि अन्य साहाय्येन वा येषां पदार्थानां बोधः न भवति, तेषां पदार्थानां बोधः वेदेन भवति इति वेदस्य वेदता। वेद इत्यस्य अर्थः एव ज्ञानं खलु। इति कारणेन वेदबाह्यत्वात् तेषाम् अत्र समाहारः नास्ति। म्लेच्छादि प्रस्थानवत् परंपरयापि पुरुषार्थानुपयोगित्वात्। यदि बौद्धानां जैनानां प्रस्थानानां विचारः तर्हि कुतो न म्लेच्छ प्रस्थानानां विचारः? तस्मिन् काले अभारतीयाः म्लेच्छाः इति कारणेन, म्लेच्छाः नाम इदानीं यद् वयं वदामः इस्लाम, क्रिश्चियन, पारसी इत्यादि सर्वे तस्मिन् काले म्लेच्छाः इति। तेषां यथा वयं विचारं न कुर्मः तथैव यद्यपि एते भारतीयाः संस्कृतेन वदन्ति, वस्त्रधारणादिकम् अस्मत् सदृशमेव कुर्वन्ति, किञ्च वेदं तिरस्कृत्य वदन्ति, सर्वं शून्यम् इति वदन्ति, सर्वं क्षणिकम् इति वदन्ति,
इति कारणेन पुरुषार्थान् उपयोगित्वात् धर्म अर्थ काम मोक्ष एते चत्वारः पुरुषार्थाः इति वेदातेव वयं ज्ञातवन्तः। पुरुषार्थ चतुष्टय साधनमेव अस्माकं लक्ष्यं भवति। तत्र एतेषां साक्षात् सम्बन्धः नास्ति, परम्परया अपि सम्बन्धो नास्ति। किञ्च पुरुषार्थ विघातकानि एतानि दर्शनानि भवन्ति। यतोहि वेदं तिरस्कृत्य सर्वाः मर्यादाः त्यक्त्वा इमानि दर्शनानि चलन्ति इति कारणेन पुरुषार्थं घातयन्ति इमानि प्रस्थानानि इति तानि उपेक्षणीयानि एव, तेषाम् उपेक्षा एव कर्तव्या, तेषां चिन्तनम् अनावश्यकम्। तर्हि किं सिद्धम्? 14 एव प्रस्थानानि। चतुर्भिः उपवेदैः सह यदि चतुर्णाम् उपवेदानां पृथक् चिन्तनं कुर्मः तर्हि 18 वा वदन्तु। किञ्च महर्षिः याज्ञवल्क्यः 14 उक्तवान् इति कारणेन 14 तावदेव। अग्रे तदेव वदन्ति, इह च साक्षात् वा परम्परया वा पुमर्थोपयोगिनां वेदोपकरणानामेव प्रस्थानानां भेदो दर्शितः, ततः न न्यूनत्व शङ्कावकाशः। मनुस्मृतौ मनुः वदति, इतिहास पुराणाभ्यां वेदं समुपबृंहयेत् बिभेत्यल्पश्रुताद् वेदः मामयं प्रहरेदिति, अथवा प्रहरिष्यति पाठवेदः। बहुषु स्थलेषु किञ्चित् भेदेन अयं भावः दृश्यते। इतिहासैः पुराणैश्च वेदार्थस्य उपबृंहणं कर्तव्यम्। केवलं वेदस्य अध्ययनेन वेदार्थः सम्यक् प्रकटितो न भवति, सम्यक् स्पष्टो न भवति। परमतात्पर्यं वेदार्थः एव। तदेव माधवाचार्यः नाम विद्यारण्यः वेदभाष्यस्य प्रत्येकस्मिन् अध्याये अन्ते वदति, पुमर्थांश्चतुरोदेयाद् विद्यातीर्थो महेश्वरः। आरंभे वदति, यस्य प्रसादात् नहीं, यस्य निश्वसितं वेद यो वेदेभ्योऽखिलं जगत निर्ममेतमहं वन्दे विद्यातीर्थ महेश्वरम्। अध्यायस्य आरंभे वदति, प्रकरणस्य आरंभे वदति, प्रकरणस्य अन्ते वदति, वेदार्थस्य प्रकाशेन तमोहार्दं निवारयन् पुमर्थांश्चतुरोदेयात् विद्यातीर्थो महेश्वरः। सः परमेश्वरः पुमर्थांश्चतुरः देयात् इति। एवं सर्वैः अंगैः उपांगैः उपविद्याभिः वेदार्थः एव उपबृंहणीयः। वेदार्थः नाम परमेश्वरः, वेदार्थो नाम धर्मः। वेदार्थः एव धर्मः, वेदार्थः एव परमेश्वरः। तस्मात् न न्यूनत्व शङ्कावकाशः। अधिक संख्या अपि न वक्तव्या, न्यून संख्या अपि न वक्तव्या इति संख्या कथने शास्त्रकाराणां तादृशी निष्ठा भवति। यथा तर्कसंग्रहे वयं पश्यामः 7 पदार्थाः, तर्हि 7 इत्यस्य तात्पर्यं 6 न सन्ति, 8मः पदार्थः अपि नास्ति, 7 एव। तद्वत् अत्रापि एवं भूमिकाम् उक्त्वा अग्रे आचार्याः वदन्ति, अस्तु मध्ये किमपि प्रश्नाः भवन्ति चेत्
किमपि चिन्तनम् अधिकम् आवश्यकं चेत् तदपि वक्तुं शक्यते। सर्वेषां तत्रापि स्वागतम्। अग्रे वदन्ति अथ संक्षेपेण येषां प्रस्थानानां स्वरूपभेदे हेतुः प्रयोजनभेदः उच्यते। किमर्थं बालानां व्युत्पत्ति। बालानाम् इत्यस्य अर्थः अल्पवयसां कुमाराणाम् इति न तात्पर्यम्। अधीत व्याकरणशास्त्रम् अधीत काव्यशास्त्रम् तत्तु न्यायविषयः अस्ति। भवतु वयः कियद्वा भवतु, कति वा शास्त्राध्ययनम् अस्तु, यावत्पर्यन्तं वेदार्थः न स्पष्टः तावत्पर्यन्तं सः बालः एव इति। ते सर्वे अत्र बालाः। बालः इत्यस्य तात्पर्यं वयसा बालः 8 वर्षीयः 5 वर्षीयः इति न। सः 70 वर्षीयः वा भवतु, 80 वर्षीयो वा भवतु, 1000 वर्षीयो वा भवतु। महाराष्ट्रे कश्चन आसीत् योगी चाङ्गदेवः इति। तस्य आयुः 800 न 1400 1400 वर्षीयः सः महासिद्धः। ज्ञानेश्वरः 16 वर्षीयः। किञ्च ज्ञानेश्वरः वदति अयं बालः। अनधीत वेद। यतोहि वेदार्थः तस्य स्पष्टो नास्ति, वेदार्थे तस्य भ्रमः अस्ति, तस्मात् सः बालः इति कारणेन वयं सर्वेपि अत्र बालाः एव। यद्यपि अहमत्र वक्ता इति, किञ्च वक्ता न, अहमपि बालः एव। वयं सर्वे मिलित्वा आचार्याणाम् आश्रयेण किमपि अग्रे गन्तुं प्रयतामहे, तावदेव। सत्यं खलु? तर्हि प्रस्थानानां स्वरूपं किं, प्रयोजनं किम् इति बालानां बोधाय वक्ष्ये इति प्रतिज्ञातम् आचार्यैः। प्रथमं वेदः। तर्हि वेदस्य किं स्वरूपं, किं प्रयोजनं? धर्म ब्रह्म प्रतिपादकम् अपौरुषेयं प्रमाणवाक्यं वेदः। अपौरुषेयत्वं प्रमाणवाक्यत्वं तस्य स्वरूपं, धर्मस्य ब्रह्मणः प्रतिपादनं तस्य प्रयोजनं। धर्मस्य ब्रह्मणः च प्रतिपादनं कर्तुं सर्वसमर्थः कः? केवलं वेदः एकः एव, न अन्यः। तर्हि वेदस्य स्वरूपं कथं? पुनः विशेषेण वदति स च मन्त्रब्राह्मणात्मकः। यथा महर्षिः आपस्तम्भः वदति, मन्त्रब्राह्मणात्मको मन्त्रब्राह्मणं वेदो नामधेयम् इति किमपि तस्य वाक्यमस्ति महर्षेः आपस्तम्भस्य। स्मरति वा? किं वाक्यं तत्? मंत्रब्राह्मणात्मको वेदः इति तस्य तात्पर्यं। वाक्यं न स्मरामि, अस्तु। तर्हि मन्त्रत्वं नाम किं, ब्राह्मणत्वं नाम किं? मन्त्रब्राह्मणयोः भेदः कः? तदर्थं वदति अनुष्ठानकारकभूतद्रव्यदेवता प्रकाशकत्वं मन्त्रत्वम्। अनुष्ठानार्थं यद्द्रव्यं भवति, या च देवता भवति, तयोः द्वयोः प्रकाशनं येन वेदेन भवति सः वेदः मन्त्ररूपः। द्रव्यस्य देवतायाश्च प्रकाशनं करोति मन्त्रः। यदि
सामान्यतया वक्तव्यं तर्हि येन वाक्येन अनुष्ठानं क्रियते तद्वाक्यं मंत्रवाक्यं किं कर्तव्यं कथं कर्तव्यम् इति येन वाक्येन उच्यते तद्वाक्यं ब्राह्मणवाक्यं लौकिकभाषायाम्। अवगतं वा? प्रक्रिया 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 येषु भवति तद् ब्राह्मणं यत् उपयुज्यते सः मन्त्रः। यदि यत्र क्षीरः अस्ति अहं पिबामि चमसः इति तत्र तेन अहं यत् पिबामि। यथा एकम् उदाहरणं वदामि। महाभिषेके इति कश्चन प्रकरणमस्ति। यः राजा सम्राट् भवितुम् इच्छति तस्य कृते कश्चन विधिः शास्त्रेण प्रतिपादितः वेदेन प्रतिपादितः। महाभिषेके इति तस्य नाम। तत्र अनेकानि द्रव्याणि अनेके विशेषाः भवन्ति। तत्र सुराकंस हस्ते आदधाति स्वादिष्ठया मदिष्ठया इति मन्त्रेण इति वदति। तर्हि अनेन मन्त्रेण किं कर्तव्यं तत् येन वाक्येन सूच्यते तद्वाक्यं ब्राह्मणवाक्यमिति। सोऽपि वेदः। तस्मादेव महर्षिः महेशयोगी वदति स्म अपौरुषेयवेदस्य भाष्यमपि अपौरुषेयम्। अपौरुषेयस्य वेदस्य पौरुषेयं भाष्यं कथम्? सत्यं वेदार्थचिन्तने सति ब्राह्मणं विना किमपि वक्तुं न पारयामः। अयं मन्त्रः पुरोणवाक्यत्वेन योजनीयः, अयं मन्त्रः याज्यात्वेन विनियोज्यः। इदं कथं निर्णेतुं शक्यते? इतोपि एकम् उदाहरणं वदामि। यदि कश्चन तेजस्कामः अथवा ब्रह्मवर्चसकामः यज्ञं कर्तुं प्रवर्तते, मम तेजोभिवृद्धिः भवतु, मम ब्रह्मवर्चसवृद्धिः अभिवृद्धिः भवतु इति, तर्हि तत्र स्विष्टकृत यागे, स्विष्टकृत यागः इति कश्चन यागः, स्विष्टकृत यागे को मन्त्रः वक्तव्यः? अस्य निर्णयः कः कुर्यात्? को वा समर्थः तत्र? वेदः एव। तर्हि वेदः एव वदति गायत्र्यौ स्विष्टकृतः संयाज्ये कुर्वीत तेजस्कामो ब्रह्मवर्चसकामः तेजस्वी ब्रह्मवर्चसी भवति य एवं विद्वान् गायत्र्यौ कुरुते। एवं ज्ञात्वा यः गायत्री छन्दस्केन मन्त्रेण होमं करोति सः तेजस्वी भवेत्, सः ब्रह्मवर्चस्वी भवेत्। यदि कश्चन आयुष्कामः तर्हि उष्णिक् छन्दस्केन मन्त्रेण होमः भवेत्, स्वर्गकामः अनुष्टुप् छन्दस्केन मन्त्रेण कुर्यात्। एवं इमानि वाक्यानि ब्राह्मणवाक्यानि यत्र विधिः बोध्यते। अवगतं? विधिवाक्यं विधेयवाक्यं। तर्हि ब्राह्मणं नाम विधेयवाक्यं, मन्त्रो नाम विधिवाक्यम्। अस्तु, तर्हि ते मन्त्राः कति विधाः? मन्त्रब्राह्मणयोर्वेदनामधेयमिति कथितं खलु। तर्हि मन्त्राः कति विधाः? तर्हि वदन्ति ऋग्यजुस्सामभेदात्। केचन मन्त्राः
ऋक् संज्ञकाः, केचन मंत्राः यजुः संज्ञकाः, केचन मंत्राः साम संज्ञकाः। तर्हि ऋक् नाम किं, यजुः नाम किं, साम नाम किं तद् अग्रे वदन्ति। पादबद्ध गायत्र्यादि छन्दो विशिष्टाः ऋचः अग्निमेळे पुरोहितम् इत्याद्याः ऋचः इति। ऋचः नाम किं? यत्र गायत्री, उष्णिक, अनुष्टुप्, बृहति, पंक्ति, त्रिष्टुप्, जगति इत्यादि छन्दशास्त्रे महर्षिणा पिंगलेन प्रतिपादितानि छन्दांसि यत्र प्राधान्येन भवन्ति। छन्दसां लक्षणं भवति, तत्र नियमो भवति, अक्षर संख्या नियमः भवति, पाद संख्या नियमो भवति। तदेव पादबद्ध, अष्टाक्षरो वै पादः, एकादशाक्षरो वै पादः, द्वादशाक्षरो वै पादः। प्रायः पादेषु अक्षर संख्या एषा एव प्रधानतया। गायत्री छन्दसि, उष्णिक छन्दसि, अनुष्टुप् छन्दसि, बृहति छन्दसि, पंक्ति छन्दसि अष्टाक्षरो वै पादः। उष्णिक छन्दसि तृतीयः पादः द्वादशाक्षरो भवति। बृहति छन्दसि अपि एकः पादः द्वादशाक्षरो भवति। पादत्रयं बृहत्यौ अपि पादत्रयं अष्टाक्षरात्मकं भवति। उष्णिक छन्दसि पादद्वयम् अष्टाक्षरात्मकम्, एकः पादः द्वादशाक्षरात्मकः एवं भवति। त्रिष्टुप् छन्दः, त्रिष्टुप् छन्दसि एकादशाक्षरो वै पादः, जगति छन्दसि द्वादशाक्षरो वै पादः एवम्। अस्तु, तर्हि पादबद्ध गायत्र्यादि छन्दो विशिष्टाः मंत्रः ऋक् संज्ञकाः, तेषां संग्रहः यत्र अस्ति तं वेदं ऋग्वेदमिति लोके वदन्ति। तत्र मंत्राणां संग्रहः यत्र भवति तस्य नाम संहिता इति भवति। ब्राह्मणस्य संग्रहः एकत्र भवति, तस्य नाम ब्राह्मणम् इत्येव भवति। यजुर्वेदे पुनः शुक्लयजुर्वेदे तु एषः एव नियमः। कृष्णयजुर्वेदे किञ्चित् पार्थक्यं दृश्यते। कृष्णयजुर्वेदस्य या तैत्तिरीय संहिता इति इदानीं प्रसिद्धा, कृष्णयजुर्वेदे अपि यदि वयं चरणव्यूहं पश्यामः अथवा महाभाष्ये महर्षेः पतञ्जलेः अभिप्रायं पश्यामः, कृष्णयजुर्वेदेपि अनेकाः शाखाः आसन्, किञ्च इदानीं तु प्रायः तैत्तिरीय शाखा एका एव प्रसिद्धा। इदमिदानीं पुनः कठशाखा ततश्च मैत्रायणी शाखा इति तासामपि अध्ययनं केचन कुर्वन्तः दृश्यन्ते, तदर्थं प्रयासः अपि चलति। अस्तु, तर्हि तत्र को विशेषः इत्युक्तौ तैत्तिरीय संहितायां ब्राह्मणम् अपि संहितान्तर्गतभूतम् अस्ति। को भेदः शुक्लकृष्णस्य इति कश्चन प्रश्नः, तस्य समाधाने अपि इदमेव वदन्ति, यतोहि अत्र ब्राह्मणस्य मिश्रणं नास्ति, केवलं मन्त्राणाम् एव संग्रहः। तत्कारणेन इमानि शुक्लानि यजूंषि, तत्र पुनः मंत्रैः सह ब्राह्मणस्यापि संयोगकारणेन कृष्णत्वमिति एवं कश्चन विशेषः तत्र अस्ति। तथापि पुनः पृथक् ब्राह्मणम् अस्त्येव। अग्रे पुनः एषः सर्वोऽपि विषयः अस्त्येव। सामानि कानि तर्हि वदन्ति, साम्नां स्वातन्त्र्यं नास्ति, ताः एव ऋचः,
ताः इत्यस्य तात्पर्यं ऋचः, पूर्वं ऋचः इति अस्ति खलु, ताः एव ऋचः यदा गीतिविशिष्टाः भवन्ति तदा सामानि इति वदामः। सामवेदस्य ग्रन्थेषु वदन्ति ऋच्यूढं साम गीयते, ऋचाम् आधारेण एव साम्नां गानं भवति इति। अस्तु, यजुषां लक्षणं किं तर्हि वदति तदुभय विलक्षणानि यजुषि, नाम ये मंत्राः ऋचां येषाम् अन्तर्भावः न भवति, सामसु येषाम् अन्तर्भावः न भवति, अवशिष्टाः सर्वे मंत्राः यजुंषि इति। तस्मात् अथर्वसंहितायाम् अधिकास्तु ऋचः एव, किंच क्वचित् यजुंषि अपि भवन्ति, यतोहि तत्र छन्दसां स्पष्टत्वं नास्ति। ऋचां लक्षणं पादबद्ध गायत्र्यादि छन्दो विशिष्टत्वं तत् अथर्वसंहितायां सर्वत्र न भवति इति कारणेन तत्रापि पुनः किञ्च तेषां सिद्धान्तः कश्चन स्वतन्त्रः अस्ति। अस्तु, तेषाम् उदाहरणं वदति, यथा अग्निमेळे पुरोहितम् इत्यादि ऋचाम् उदाहरणम् उक्तम् आचार्येण। अग्निमेळे पुरोहितम् इत्यादि आरभ्य यथा वस्तु सहा सति इत्यन्तः यः ग्रन्थः वेदग्रन्थः यत्र ऋचां दशसहस्राणि ऋचां पञ्चशतानि च ऋचामशीतिः पादाश्च इति महर्षिः शौनकः वदति विधाने, पुनः सर्वानुक्रमे, येन दशसहस्राधिकं ऋचः भवन्ति। सः ग्रन्थः ऋग्वेदसंहिता इति वदन्ति। तद्वदेव यजुषाम् उदाहरणं वदति अग्नीदग्नीन् विहर, अग्नीत् अग्नीन् विहर। एवं अत्र छन्दोबद्धत्वं नास्ति, पादबद्धत्वं नास्ति। एवं भूताः ये मंत्राः तानि यजुंषि इति। एवं प्रकारेण मंत्राणां निरूपणं कृत्वा अग्रे ब्राह्मणस्य निरूपणं करोति। ब्राह्मणं किं, ब्राह्मणस्य स्वरूपं किं तर्हि वदति ब्राह्मणमपि त्रिविधम्, विधिरूपम् अर्थवादरूपं तदुभय विलक्षणरूपञ्च। अर्थवाद इत्युक्ते अर्थं ज्ञापयति। तत्र मीमांसकाः यस्य वेदभागस्य साक्षात् यज्ञे विनियोगो न भवति तेषां वेदमन्त्राणाम् अथवा तस्य वेदभागस्य अर्थवादत्वम् इति। नाम केवलं प्रशंसा पराणि वा स्तुतिपराणि वा तानि वाक्यानि इति। अर्थवादविषये बहु चर्चा मीमांसाशास्त्रे अपि भवति, उभयमीमांसायां भवति। पूर्वमीमांसकाः यानि वाक्यानि अर्थवादपराणि इति वदन्ति तान्येव वाक्यानि ब्रह्मप्रतिपादकानि तदेव प्रधानम् इति वेदान्तिनः वदन्ति। तस्मादेव तत्र वादः। अत्र तु विधिरूपत्वम् अस्ति किञ्चित् तत्र वादः अस्ति। अस्तु एव, मीमांसकानां विषयः एव अग्रे वदति। तत्र शब्दभावना विधिः इति भाट्टाः। विधिः नाम किं? शब्दभावना। यतोहि जैमिनिः
लक्षणमेव करोति चोदनालक्षणोऽर्थो धर्मः। तत्र धर्मः इत्यस्य तात्पर्यं यज्ञः, वेदप्रतिपादितः यज्ञः एव धर्मः। तदर्थमेव मीमांसाशास्त्रं तत्र वदति चोदनालक्षणः अर्थः धर्मः, नाम प्रेरयति, चोदयति, प्रचोदयति। सः एव विधिः। यानि वाक्यानि यज्ञे प्रेरयन्ति तानि वाक्यानि विधिवाक्यानि, ब्राह्मणवाक्यानि। ब्राह्मणवाक्यं विधिवाक्यं, मन्त्राः नाम विधेयाः। पूर्वं मया अन्यत् कथितं प्रायः। विधिवाक्यं नैव इदानीं विधिवाक्यं ब्राह्मणं, विधेयवाक्यं मन्त्रः। शब्दभावना विधि इति भाट्टानां मतं। नियोगः विधि, नियोगः अथवा नियमः, नियोगः विधिः इति प्राभाकराः। तत्र मीमांसकानां स्वतन्त्रतया प्रस्थानद्वयमिति वक्तुं शक्यते। मतद्वयमस्ति, प्राभाकराः भाट्टाः इति। प्राभाकराः वदन्ति, प्रभाकरानुयायिनः, नियोगः एव विधिः, भावना एव विधिः इति भाट्टाः वदन्ति। द्वौ अपि तत्र पूर्वमीमांसकाः, उभौ अपि पूर्वमीमांसकौ। अन्ये सर्वे किं वदन्ति, इष्टसाधनता विधिः, येन अस्माकम् इष्टसाधनं भवेत् सः एव विधिः इति तार्किकादयः अन्ये सर्वे। सः विधिरपि चतुर्विधः। उत्पत्ति अधिकार विनियोग प्रयोग भेदात्। तस्य स्वरूपं संक्षेपेण अत्र वदन्ति ते, यतो हि अयम् अत्यन्तं सूक्ष्मः विषयः। किञ्च पूर्वं मीमांसायामेव सर्वेषां बलम् आसीत् इति कारणेन यदा मीमांसाविषयः आगच्छति तदा व्यासः भवति, अन्यत्र समासो भवति, किञ्च मीमांसाविषयमात्रं व्यासः भवति। कर्मस्वरूपमात्रबोधकः विधिः, सः एव उत्पत्तिविधिः इति। यथा आग्नेयः अष्टाकपालो भवति। आग्नेयः अग्निदेवता सम्बन्धी। एकः यज्ञः अस्ति, तत्र अग्निः देवता। अग्नये आहुतिः देया। तत्र द्रव्यं भवति पुरोडाशः। पुरोडाशः इति द्रव्यस्य नाम। पुरोडाशस्य श्रपणं कर्तुं साधनभूताः भवन्ति कपालाः। तत्र कस्य देवस्य पुरोडाशे कति कपालाः योजनीयाः इत्यत्र वेदे विशेषः अस्ति। तदत्र वदन्ति। आग्नेयः अष्टाकपालो भवति। यदि आग्नेयः पुरोडाशः श्रपणीयः तर्हि सः पुरोडाशः अष्टाकपालो भवेत्। कपालः इति मृज्जातः खण्डः, भर्जितः मृत्खण्डः। मृत्खण्डः न तु मस्तकं। कपालः इति मम अवगमनं तु तस्मादेव स्पष्टं वदामि। यथा वयं वदामः भवतः हस्ते घटः अस्ति, मृद्घटः, मृत्तिका निर्मितः कलशः अस्ति। तस्य अवयवाः के? तत्र कपालाः इति वदन्ति। यदि घटः भिद्यते तर्हि अनेके अवयवाः भवन्ति, तेषां संज्ञा कपालः इति भवति। कपालः इति
केवलम् एषः एव कपालः इति न, सामान्यतया लोके कपालः किञ्चित् तथा नास्ति। वस्त्रे तन्तवः, घटे कपालः, वस्त्रमिति तत्र तन्तूनामेव समवायः समवायः तत्र घटः कपालः खण्डानि तदर्थम् अस्तु। तर्हि आग्नेयः पुरोडाशः अष्टाकपालो भवति, एवं विधिवाक्यं भवति। एवं ब्राह्मणस्य कश्चन भागः एवम् अस्ति। इति कर्तव्यताकस्य करणस्य यागादेः फलसम्बन्धबोधकः विधिः अधिकारविधिः। कश्चन यागः स्वर्गकामः ज्योतिष्टोमेन यजेत, आयुष्कामः किम् आयुष्कामेष्ट्या यजेत, एवं वाक्यानि भवन्ति। तैः वाक्यैः एव ज्ञायते अस्याः कामनायाः पूर्तये को यज्ञः। एवं यानि वाक्यानि भवन्ति, अत्र उदाहरणत्वेन एकं वाक्यं प्रदर्शितं, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति यद् वाक्यमस्ति। एवं भूतानि वाक्यानि तत्र चतुर्षु अधिकारमिति अस्ति खलु द्वितीयम्, अधिकारविधिबोधकानि ईदृशानि वाक्यानि भवन्ति। अनन्तरं तृतीयः अस्ति विनियोगः, अंगसंबंधबोधकः। साक्षात् यज्ञस्य बोधो न भवति, किंच यज्ञस्य कश्चन अंगं तस्य अंगस्य बोधः तेन वाक्येन भवति। तादृशानि वाक्यानि विनियोगविधिवाक्यानि, तानि अपि ब्राह्मणवाक्यानि एव। तत्र उदाहरणं व्रीहिभिर्यजेत, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत, एतत् कथितं। किंच पुनः मनसि भवति केन यजेत, द्रव्यं किम्? दर्शपूर्णमासौ तु यज्ञस्य नामनि, दर्शेष्टिः इति एकः यज्ञः यः अमायां भवति, सः अमायाः एव अपरं नाम भवति दर्शः। पूर्णिमासि पौर्णमासी तु पूर्णिमा, पूर्णिमायाः एव अपरं नाम भवति पौर्णमासी। तर्हि पौर्णमास्यां यः यज्ञः भवति तस्य नाम पौर्णमासेष्टिः। दर्शेष्टिः पौर्णमासेष्टिः इति प्रतिमासे भवति। यतोहि मासे पक्षद्वयम्, एकस्य पक्षस्य अन्ते पूर्णिमा भवति, अपरस्य पक्षस्य अन्ते अमा भवति, सत्यं खलु? तर्हि एतयोः द्वयोः यागयोः आचरणेन स्वर्गः प्राप्यते इति कथितं। किंच यागकरणे, यागकरणं नाम देवता उद्देशेन द्रव्यस्य विनियोगः। अग्नौ अग्नौ देवता उद्देशेन द्रव्यत्यागः। तर्हि अनेके प्रश्नाः भवन्ति, किं द्रव्यं, कीदृशं द्रव्यं, कियद्द्रव्यं, तत्र को मन्त्रः, तद्द्रव्यं कथं स्वीकर्तव्यं, कथं सम्पादनीयम् एवं। तर्हि अंगसंबंधबोधकः विधिः विनियोगविधिः, इमानि सर्वाणि अंगानि यज्ञस्य। अंगसंबंध प्रतिपादकानि यानि वाक्यानि तानि विनियोगविधिवाक्यानि ब्राह्मणान्तर्भूतानि। द्वितीयम् उदाहरणं समिधो यजति, कुत्रचित् व्रीहिभिर्यजति इति वदति, कुत्रचित् समिधो यजति इति वेदः वदति, कुत्रचित् आज्येन जुहुयात् इति वदति। द्रव्यभेदेन यागभेदो भवति, देवताभेदेन द्रव्यभेदेन एवं।
तथैव सांग प्रधान कर्म प्रयोग ऐक्य बोधकः पूर्वोक्त विधित्रय मेलन रूपः प्रयोग विधि। चतुर्थम यत् कथितं खलु, चतुर्थम किमस्ति? प्रयोग विधि। उत्पत्ति विधि, अधिकार विधि, विनियोग विधि, प्रयोग विधि इति। तत्र उत्पत्ति विधि नाम आग्नेयः अष्टाकपालो भवति एवम्। अनन्तरम् अधिकार विधि नाम दर्शपूर्णमासाभ्यां स्वर्गकामः यजेत। यदि स्वर्गकामः कश्चन अस्ति तर्हि सः दर्शपूर्णमासाभ्यां यजेत, न तु अन्येन यज्ञेन। कामः भिन्नः चेत् यज्ञः अपि अन्यः भवेत् एव। अङ्गसम्बन्धीनि वाक्यानि, विनियोगवाक्यानि, त्रयाणामपि वाक्यानां, त्रयाणामपि विधीनां संग्राहकः समुच्चय रूपः यः वेदभागः तस्यैव प्रयोग विधिः इति ब्राह्मणान्तर्गतत्वं वदति। सः कुत्र अस्ति प्रयोग विधिः? तर्हि श्रौते इति एके। केषाञ्चन मतं प्रयोग विधिः श्रौते अस्ति। श्रौते इत्यस्य नाम श्रौतसूत्रेषु अथवा श्रौतयज्ञेषु। कल्प्ये इति अपरे। वेदस्य षडङ्गेषु कल्पमिति एकम् अङ्गमस्ति खलु, तदत्र कल्प इत्यस्य तात्पर्यम्। अत्र यकारः कथम् आगतः अहं न जाने। इदं कल्पे इति भवेत्, कल्पे इति अपरे, अथवा कल्प्यः इति अपरे। नाम तत्र प्रयोगः कल्प्यः। अवगतं वा? प्रयोगः द्रव्य देवता कामना सर्वेषां देशकालपात्रादीनां विचारेण प्रयोगः कल्प्यः। तेन अर्थेन वा भवितुमर्हति। यतोहि श्रौत इति कथनेनैव सूत्राणाम् अन्तर्भावः भवति। यद्यपि लोके कल्पसूत्रमिति वदन्ति, किञ्च तेषां शास्त्रीयनाम तु श्रौतसूत्रमित्येव। यथा आपस्तम्भश्रौतसूत्रं, बौधायनश्रौतसूत्रम्, आश्वलायनश्रौतसूत्रं, कात्यायनश्रौतसूत्रं। तत्र कोऽपि आपस्तम्भकल्पसूत्रम् इति न वदति, श्रौतसूत्रमित्येव वदति। अन्यच्च कल्प इति कथनेन केवलं श्रौतसूत्राणि एव न, यतोहि अग्रे वदन्ति कल्प इति यत् वेदस्य अङ्गं तत्र तु चतुर्विधानां सूत्राणां, श्रौतसूत्राणां, धर्मसूत्राणां, गृह्यसूत्राणां, शुल्बसूत्राणां च समाहारः कल्पमिति। कल्पं नाम, कल्पो नाम केवलं श्रौतसूत्रमिति न। तस्मात् अत्र कल्प्यः इत्यस्य तात्पर्यं एवं भवितुमर्हति। कल्प्यः, प्रयोगः कल्प्यः। यदि भवान् यजमानः, भवतः मनसि काचन कामना अस्ति, भवान् गुरुं पृच्छति किं कर्तव्यं, तर्हि भवतः सामर्थ्यं, देशः, कालः, पात्रं, कामनास्वरूपं सर्वं विचिन्त्य सः उपायं सूचयति। सः निर्णयं करोति। सः सर्वेषां शास्त्राणां चिन्तनं कृत्वा तस्य यादृशं ज्ञानं तदनुगुणं चिन्तनं कृत्वा भवतः क्षेमाय सः उपायं कल्पयति। यथा वैद्यः किं करोति? ग्रन्थेषु ज्वरः इति कश्चन रोगः, ज्वरस्य निवारणाय
अनेकानि औषधानि अनेकविधानि औषधानि च सन्ति, अनेकविधाः प्रयोगाश्च सन्ति। सर्वम् एकस्मै एकस्मै सः न वदति। तर्हि देशकालपात्रं दृष्ट्वा विचिन्त्य अस्य सामर्थ्यं किम्, अस्य वयः कति, इदानीं कः ऋतुः, सर्वं विचिन्त्य सः वदति। कस्मैचित् भस्मौषधं वदति, कस्मैचित् आसवम् औषधं वदति, कस्मैचित् चूर्णम् औषधं वदति, अन्यस्मै अन्यविधम् औषधं वदति। एवं नाम सः औषधस्य कल्पनां करोति। तद्वत् अत्रापि यः ऋत्विक् भवति, याजकः भवति, याजकः वा, सत्यं याजकः, यः यज्ञं करोति सः यजकः, यः कारयति सः याजकः, याजकः, सत्यं खलु, याजकः। यथा चालकः, चलतीति चलकः इति वक्तव्यं। तर्हि चलतीति व्याकरणविषयः। किञ्च यः चालयति तं चालकं वदामि, यः चलति तं किं वदामः? चलकः एव भवेत्। चलः, यः चलति सः चलः तद् याजकः। तर्हि सः याजकं यथा याचकः, यः याचनं करोति, तत्र तु अन्यद् भवति याचनमिति। याजकः यः यजनं कारयति। तर्हि याजकं प्रति गत्वा सः स्वकीयं सर्वं वदति, ततः परं सः चिन्तयति। चिन्तयन् एकम् उपायम्, एकं यज्ञं सूचयति। सः एव प्रयोगः भवति, सः कल्प्यः इति। तो श्रौते इत्येके, कल्प्ये इति अपरे। अस्तु, इदं सर्वं कर्म कीदृशं भवति? तस्य कर्मणः स्वरूपं द्विविधं, गुणकर्म अर्थकर्म चेति। तत्र क्रतुकर्मकारकाणि आश्रित्य विहितं गुणकर्म। समयं पश्यतु। समाप्तः वा? 8:30 एव उक्तवन्तः तत्र। अस्तु तर्हि, अस्तु तर्हि, तर्हि समापयामः वा? अस्तु तर्हि अद्य यथाशक्ति यथामति किञ्चित् विवृतम्। अत्रापि अनेके प्रश्नाः भवेयुः, समाधानं स्वचिन्तनेन पुनः कर्तुं शक्यते। अत्र यावत्पर्यन्तं मीमांसाविषयः तावत्पर्यन्तमेव काठिन्यम् अस्ति, अग्रे काठिन्यं नास्ति। अग्रे तु ग्रन्थाः सुलभाः एव। विषयस्तु अस्माभिः अवगन्तव्यः। विषयः कः इत्युक्तौ कति विद्यानाम् अध्ययनम् अस्माकं कर्तव्यम्, अस्माकं धर्मः। मम तात्पर्यम् एतावदेव अस्ति, यद् वयं संस्कृतं पठामः, संस्कृतभारतेः घोषणावाक्यं किमस्ति? सम्भाषणतः शास्त्रपर्यन्तम्। सम्भाषणम् अस्माभिः अवगतम्, कौशलम् अवगतम्। इदानीं तस्य पर्यवसानं कुत्र भवेत्? सम्भाषणसामर्थ्यं वा, संस्कृतज्ञानं वा, भाषाज्ञानं प्राप्तं, तस्य पर्यवसानं कुत्र भवेत्? स्वतः एव मनसि जिज्ञासा भवति, इतोपि किमपि पठामि, इतोपि किमपि पठामि, किं पठामि, किं पठामि इति अनेके पृच्छन्ति। तदर्थं मम मनसि आगतं, कुतो न अयं विषयः सर्वेषां पुरतः स्थापयामि इति। यतोहि किं पठनीयम्
इत्यस्मिन् विषये एव अत्र मधुसूदन सरस्वती स्वामिचरणाः अस्मान् उपादिशवन्तः उपदेशितवन्तः उपदेशम् अकुर्वन् इति कारणेन तेषाम् आधारेण शास्त्रीयपद्धत्या वयं तर्हि एतानि शास्त्राणि इमाः विद्याः प्रत्येकः सर्वासां विद्यानाम् अध्ययनं कुर्यात् कर्तुं शक्नोति इति नास्त्येव किञ्च अहम् इदं पठामि एवं प्रकारेण वा भवतु सर्वासामपि विद्यानां रक्षणं वयं कुर्मः यथा धर्मो रक्षति रक्षितः तद्वत् विद्या रक्षति रक्षितः विद्याः रक्षन्ति रक्षिताः इति कारणेन विषयोऽयं स्वीकृतः परमतात्पर्यं यतो हि वयं भारतीयाः भायां रताः भारतीयाः भा इत्यस्य ज्ञानप्रभा सामान्यः प्रकाशस्तु भा इत्यस्य अर्थः प्रकाशः भाति प्रकाशते भायां रतः प्रकाशे रतः यदि तत्र सूर्यप्रकाशः वा दीपप्रकाशः एव अपेक्षितः तर्हि स तु सर्वत्र विद्यते किं पुनः भारतस्य भारतत्वं सूर्यप्रकाशे यः प्रकाशते सः एव भारतः वा न खलु भारतस्य भारतत्वं भा नाम ज्ञानं प्रकाशः नाम ज्ञानप्रकाशः ज्ञानप्रकाशे ये रताः ज्ञानार्जने ये रताः भवन्ति ते एव भारताः वस्तुतः भारतीयः इति वक्तुम् आवश्यकता नास्ति भारतः यतो हि वेदे अपि बहुत्र भारत इति सम्बोधनम् अस्ति भारत इति अनन्तरं नाम आगतम् इति अनेके वदन्ति यद्यपि पुराणेषु पूर्वम् अजनाभवर्षम् इति अन्यत् किमपि नाम आसीत् प्रथमः दौष्यन्तिः अनन्तरं दाशरथिः अनन्तरं तृतीयः किं ऋषभस्य पुत्रः भरतः तेषां त्रयाणाम् आधारेण भारत इति नाम जातम् इति वदन्ति तद् अनावश्यकं भारत इति नाम वेदे प्रसिद्धमस्ति किं महाभारतस्य समारोप संदर्भे व्यासः वदति इति विद्यातपोयोनिः अयोनिर्विष्णुरीडितः वाग्यज्ञेनार्चितो देवः प्रीयतां मे जनार्दनः सर्वाणि अपि कर्माणि परमेश्वरार्पण स्वरूपाणि वयं वदामः अपि कृष्णार्पणमस्तु ब्रह्मार्पणमस्तु कुतः यतो हि सः योनिः सर्वेषां कारणं योनिः नाम कारणं विद्या तपो योनिः नाम विद्यागम्यः तपोगम्यश्च परमात्मा विद्यागम्यः भवति तपोगम्यः भवति तदर्थम् आजीवनं किं कर्तव्यं विद्यार्जनं तपोवृद्धिः वस्तुतः भारतीयानां भारतीयत्वं भारतानां भारतत्वम् अत्र अस्ति यत् निरन्तरं मृत्युपर्यन्तं वयं विद्यारताः तपोरताः भवामः अयम् आशयः तदर्थमेव रामायणस्य आरम्भे एव तपस्वाध्याय निरतम् तपः स्वाध्याय स्वाध्यायो नाम विद्या तपः विद्या एतदेव भारतानां प्रधानं तत्र कति विद्याः काः का विद्याः पठनीयाः इति अद्य आरब्धं यथावकाशम् अग्रे पुनः कदाचित् चिन्तयामः स्वयमपि सर्वे चिन्तनं कर्तुम् अर्हन्ति कश्चन प्रश्नाः सन्ति चेत् पुनः तद्विषये अपि चिन्तनं भवेत्
इदानीं प्रार्थनामन्त्रम् उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यः धन्यवादाः। शुभरात्रिः। पुनर्मिलामः। तावत् शुभमस्तु। अवगतं वा?